हरि ओम। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुंच प्रणमामि पुनः पुनः। सर्वप्रथममहमद्य भवतां समेषां गुरुपूर्णिमायाः हार्दिक्याः शुभाशयाः मया प्रदीयन्ते। अद्य अहं पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। यद्यपि अद्य गुरुपूर्णिमा, चिन्तयामि यत् मध्ये मध्ये दूरभाषाङ्कमाध्यमेन जनाः सम्पर्कं कुर्वन्ति, अतः व्यवधानं भवति। तथापि व्यवधानं परित्यज्यापि अद्यापि पाठः पाठनीयः इति धिया अद्य अहं पुनः भवतां समेषां पुरतः उपस्थितोऽस्मि। यथा अहं स्मरामि यद् इतः पूर्वं संस्कारविषये पक्षत्रयम् उपस्थापितवान् आचार्यः। विषयस्य संस्कारः कर्तव्यः, इन्द्रियस्य संस्कारः कर्तव्यः, विषयेन्द्रिययोः उभयोः संस्कारः कर्तव्यः। एतद्विषयकं पक्षत्रयम् उपस्थापितवान्। तत्र अस्मन्मते यः सिद्धान्तपक्षः वर्तते, सः पक्षः अयमस्ति यद् इन्द्रियस्यापि संस्कारः, विषयस्यापि संस्कारः। अत्र विषयपदेन स्फोटाख्यः शब्दः ग्राह्यः वर्तते, इन्द्रियपदेन ध्वनेः ग्रहणं भवति। अर्थात् ध्वनेः अपि संस्कारः कर्तव्यः, शब्दस्यापि संस्कारः कर्तव्यः। ध्वनिना संस्कारितः यः शब्दः, सः शब्दः एव स्फोटाख्यः शब्दः अर्थबोधं प्रति कारणं भवति। अयं विषयः प्रतिपादितः वर्तते पूर्वेषु कारिकात्रयेषु। अद्य या कारिका विद्यते पाठनाय स्फोटरूपाविभागेन इति, अस्यां कारिकायाम् अथवा अनया कारिकया माध्यमेन आचार्यः इदमुपस्थापयति यद् एकं मतं विद्यते यद् ध्वनिस्फोटयोर्मध्ये भेदः नास्ति। अपरः मतः विद्यते यद् ध्वनिस्फोटयोर्मध्ये भेदः अस्ति। तत्र किं युक्तम् अस्ति, किं समीचीनं वर्तते इत्यादि विषये ध्वनिस्फोटयोर्मध्ये भेदः अभेदो वा, अयमस्ति विषयः। तत्र कः भेदः, किञ्च कारणं यद् ध्वनिस्फोटयोर्मध्ये भेदः अभेदो वा इत्येतद्विषये, अथ च वैयाकरणानां मतं किम् अस्ति तत् सर्वम् उपस्थापयन् या सर्वम् उपस्थापयितुम् इच्छति आचार्यः, तदेव कथयति यद् स्फोटरूपाविभागेन ध्वनेः ग्रहणमिष्यते। कैश्चित् ध्वनिः असंवेद्यः, कैश्चित् ध्वनिरसंवेद्यः स्वतन्त्रः अन्यप्रकाशकः। अर्थात स्फोट रूप अविभागेन ध्वनेः ग्रहणम् इष्यते, ध्वनेः ग्रहणम् इष्यते स्फोट रूप अविभागेन। अन्यः स्वतन्त्रः प्रकाशकः ध्वनिः असंवेद्यः
स्वतन्त्रः अन्यः प्रकाशकः इति कैश्चिदिष्यते इति अन्वयः। स्फोट रूपाविभागेन इत्यस्य तात्पर्यं स्फोट रूप अविभागेन इति विच्छेदः। स्फोट रूपेण अथवा स्फोट रूपस्य अविभागः अर्थात स्फोटे ध्वनेः उपरागवशात् स्फोटाख्यः यः शब्दः तस्मिन् शब्दे ध्वनि रूप उपरागवशात् स्फोट स्वरूप अभेदेनैव ध्वनेः ज्ञानं भवति। ध्वनेः ज्ञानं स्फोटाद् भिन्नं न भवति किन्तु स्फोट रूपेणैव ध्वनेः अपि ज्ञानं भवति इति एकं मतं विद्यते। द्वितीयं मतं विद्यते अर्थात प्रथम मतस्य इदं तात्पर्यं यद स्फोट रूपाद भेदेन स्वातंत्रेण ध्वनेः ग्रहणं न भवति ज्ञानं न भवति किन्तु स्फोट परतंत्रमेव ध्वनेः ग्रहणं भवति इति एकं मतं। द्वितीयं मतम् अस्ति यद अन्यैः ध्वनिः असंवेद्यः। ध्वनिः असंवेद्यः इत्यस्य इदं तात्पर्यं यदि यथा चक्षुरादि इंद्रियाणि सन्ति, चक्षुरादीनि इंद्रियाणि सन्ति, तेभ्यः इंद्रियेभ्यः निर्धारितस्य विषयस्य ज्ञानं भवति किन्तु इंद्रियाणि स्वतः अज्ञातानि भवन्ति। स्वतः अज्ञातानि इंद्रियाणि स्वजन्य विषयस्य ज्ञान कारणानि भवन्ति। इंद्रियाणां ज्ञानं न भवति, इंद्रियाणि अज्ञातानि सन्ति। अज्ञातानि अपि इंद्रियाणि ज्ञात विषयस्य ज्ञानस्य कारणानि भवन्ति इति। तद्वदेव ध्वनिः स्वयं अज्ञातः विद्यते। स्वयं अज्ञातः ध्वनिः स्वस्माद् अन्यस्य स्फोटस्य प्रकाशकः ज्ञान कारणं भवति। यथा इंद्रियं स्वयं अज्ञातमपि इंद्रियं स्वस्माद् भिन्नस्य विषयस्य प्रकाशकं भवति इंद्रियमिति। अतः द्वितीय मते ध्वनि स्फोटयोः मध्ये भेदः अस्ति किन्तु तस्मिन् भेदेपि इदं रहस्यं यद् ध्वनिः असंवेद्यः, वेद्यः ज्ञानविषयः, असंवेद्यः ज्ञानविषयाभावः। अर्थात स्वयं ज्ञान विषयो न भवति किन्तु स्वस्माद् भिन्नस्य ज्ञानस्य कारणं भवति यथा इंद्रियाणि भवन्ति इति अस्य पद्यस्य शब्दार्थः। अस्मिन् पद्ये आगताः ये शब्दाः तेषां शब्दानाम् अर्थः। यदि तात्पर्यं वच्मि यदि अस्य पद्यस्य तदा इदमेव तात्पर्यं यद यथा प्रदीपस्य प्रकाशः आदित्यस्य वा प्रकाशः आलोकस्य वा प्रकाशः, इयं प्रसिद्धिः यद अंधकारे या अंधकारेण आवृतः तमसि विद्यमानः यः घटः तस्य घटस्य ज्ञानं प्रकाशेन भवति। प्रकाश सहयोगेनैव तस्य घटस्य ज्ञानं भवति। यः घटः अंधकारे विद्यमानः वर्तते, तमसि विद्यते, तमसि विद्यमानः अस्ति। किन्तु तमसि विद्यमानः यः घटः तस्य घटस्य ज्ञानं न भवति। कारणं किमस्ति यद्
चक्षुरेन्द्रियस्य तेन घटेन सह यह सन्निकर्षः संयोगादि सन्निकर्षः अभीष्टः तमसि कारणेन तमो कारणेन तस्य चक्षुरेन्द्रियस्य सन्निकर्षः घटेन सह न जायते। एतस्मादेव कारणात् तमसि विद्यमानस्य घटस्य ज्ञानं न भवति, किन्तु यदा प्रकाशः आगच्छति भवतु सः प्रकाशः आदित्यस्य दीपकस्य अन्यस्य कस्यचिद् वा, सः प्रकाशः किं करोति? यद अंधकारं दूरीकरोति अंधकारं, तो यदा अंधकारः दूरं गच्छति तदा इंद्रियस्य चक्षुरेन्द्रियस्य घटेन सह संबंधः भवति, सन्निकर्षः भवति। इयमस्ति रीतिः, किन्तु विचारणीयमिदं वर्तते यद यह प्रकाशः अस्ति आदित्यस्य आलोकस्य दीपकस्य वा, सः घटादिविषयदेशे गच्छति। घटादिविषयं सम्प्राप्तः भवति सः प्रकाशः। किं घटप्रकाशयोः मध्ये भेदः अस्ति अभेदो वा अस्ति? यह प्रकाशः तमः दूरं कृत्वा घटेन सह चक्षुरेन्द्रियस्य सम्बन्धकारणं भवति, तत् प्रकाश विषयोः मध्ये कः भवति? भेदः भवति अभेदः वा भवति? प्रकाश विषयोर्मध्ये भेदः अभेदो वा? तत्र मतमिदमस्ति यद सः प्रकाशः विषयाद् अविभक्त रूपः एव। विषयाद् अविभक्त रूपः वर्तमानकालिक ज्ञान विषयः यह प्रकाशः सः एव विषय प्रकाशकः। अर्थात दीपकस्य आलोकस्य वा यह प्रकाशः अस्ति, येन प्रकाशेन घटस्य ज्ञानं भवति। अंधकारे विद्यमानस्य घटस्य सः घटः विषयः, तत्र विषयाद् अविभक्त रूपः एव। अर्थात घट विषय प्रकाशयोः मध्ये कश्चन भेदः नास्ति। कथम? यथा स्फटिकमणिः विद्यते, स्फटिकमणौ स्फटिकमणौ यदा रक्त तंतोः सन्निवेशः, तत्र तंतुनिष्ठः यः रक्तधर्मः, तंतुनिष्ठः यः रक्तो गुणः, सः रक्तः गुणः या तस्य रक्तस्य प्रकाशकः भवति मणिः। तत्र मणि रक्त गुणयोः एवं न भवति यद लौहित्य गुणरहितस्य मणेः ग्रहणं भवति, लौहित्य गुणरहितस्य स्फटिकस्य ज्ञानं भवति, ग्रहणं भवति, एवं न भवति। तदेव जपा पुष्प लौहित्य उपरागाद अभेदेनैव स्फटिकस्य ग्रहणम्। अर्थात तत्र विषय
जपापुष्पनिष्ठम यद लौहित्यम तद लौहित्यस्य उपरागात् तस्य लौहित्यस्य आरोपः भवति। तो आरोपितः यः उपरागः तद अभेदेनैव स्फटिकस्य ग्रहणं भवति। यथा तद्वदेव ध्वनेः या ध्वनिरूपोपरागात् स्फोट अभेदेन ध्वनेः ग्रहणम् अगृह्यमाणश्च यः ध्वनिः स्फोटस्य प्रकाशकः। तो ध्वनिरूपोपरागेण यदा उपरागितः भवति स्फोटः ध्वनिरूपरूषितः भवति तदा ध्वनेः अभिव्यक्तः भवति स्फोटः इति। अर्थात ध्वनिमन्तरेण तस्मिन् मते ध्वनिमन्तरेण स्फोटस्य ज्ञानमेव न भवति। एवं सति इदं मतमस्ति प्रथमं मतम्। अर्थात ध्वनिस्फोटयोर्मध्ये भेदः न भवति। यथा दृष्टान्ते आगतं यद् जपापुष्पनिष्ठं यद् लौहित्यं तेन लौहित्येन उपरक्तः यः स्फटिकः तस्य स्फटिकस्य ज्ञानं लौहित्यं विना न भवति। लौहित्याद् अविभक्तरूपेणैव भवति। तद्वदेव ध्वनिरूपोपरागात् स्फोट अभेदेनैव ध्वनेः ग्रहणं ज्ञानं भवति। एवं भूतः ध्वनिरेव स्फोटस्य प्रकाशकः भवति। अतः ध्वनेः ग्रहणपरम् अर्थात ध्वनेः अभिन्नः एव स्फोटः। अथ च ध्वनिस्फोटयोः एक कालावच्छेदेनैव उपलब्धिः। यतः एतस्मिन् मते ध्वनिस्फोटयोः एक कालावच्छेदेनैव उपलब्धिः भवति। अतः उभयोर्मध्ये कालभेदाभावात् स्फोटाद् अविविक्तः स्फोटपरतन्त्रः एव ध्वनिरिति। अयमेव ध्वनिस्फोटयोः अभेदपक्षः। द्वितीयं मतं विद्यते यद् ध्वनिस्फोटयोर्मध्ये भेदः अस्ति। यथा अस्माभिरुक्तं यद् चक्षुरादीनि इन्द्रियाणि अज्ञातानि सन्ति। अज्ञातानि अपि चक्षुरादीनि इन्द्रियाणि घटादिविषयं सम्प्राप्य घटस्य प्रकाशकानि भवन्ति। अत्र हि घटेन्द्रिययोर्मध्ये इन्द्रियघटयोर्मध्ये भेदः वर्तते। कारणं घटः ज्ञातः ज्ञानविषयः, इन्द्रियम् अज्ञातमस्ति। ज्ञाताज्ञातयोः एक कालावच्छेदेन उपलब्धि न भवितुमर्हति परस्पर विरोधात्। ज्ञातः अज्ञातश्च ज्ञाताज्ञातयोः परस्पर विरोधात् यः पदार्थः ज्ञातः सः अज्ञातः न भवितुमर्हति। यश्च अज्ञातः तस्मिन्नेव काले सः ज्ञातः न भवितुमर्हति। परस्पर विरोधः वर्तते। अतः ज्ञाताज्ञातयोर्मध्ये परस्पर विरोधात् एक कालावच्छेदेन सहावस्थानासंभवात् ध्वनि इंद्रिय विषयोर्मध्ये भेदः वर्तते। यतो हि इंद्रियाणि अज्ञातानि सन्ति, विषयाः ज्ञाताः।
एवं सति उभयोः एककालावच्छेदेन अवस्थानं न संभवति इति कृत्वा यथा अज्ञातानि इन्द्रियाणि विषयस्य प्रकाशकानि भवन्ति विषयदेशं गत्वा तद्वदेव अज्ञातो ध्वनिः स्फोटाख्यस्य शब्दस्य प्रकाशकः ध्वनिः स्वयं अज्ञातः असंवेद्यः ध्वनिरसंवेद्यः ध्वनिः स्वयं अज्ञातः स्वयं अज्ञातः सन्नपि ध्वनिः विषयस्य शब्दस्य प्रकाशको भवति। एतन्मध्ये ध्वनिस्फोटयोः मध्ये भेदः वर्तते, अभेदः नास्ति। उभयोः ध्वनिरपि स्वतन्त्रः स्फोटोपि स्वतन्त्रः। स्फोटपरतन्त्रः ध्वनिः नास्ति। एतन्मते ध्वनिरपि स्वतन्त्रः यथा इन्द्रियमपि स्वतन्त्रं विषयोपि स्वतन्त्रः। विषयपरतन्त्रम् इन्द्रियं नास्ति, विषयस्य पारतन्त्रम् इन्द्रियेषु नास्ति। तद्वत् ध्वनिरपि स्वतन्त्रः स्फोटोपि स्वतन्त्रः। ध्वनिः अज्ञातः असंवेद्यः इन्द्रियवत्, विषयः ज्ञातः संवेद्यः घटवत्। अतः उभयोर्मध्ये भेदः एव अभेदः न भवितुमर्हति। अपि च स्फोटज्ञानाय ध्वनिना स्फोटज्ञानाय ध्वनिज्ञानस्य अपेक्षा न भवति। अस्य इदमेव तात्पर्यं ज्ञातव्यं यथा उक्तमेव अस्माभिः यद् चक्षुरादीनाम् इन्द्रियाणां यत् सूक्ष्मं स्वरूपं विद्यते पार्थिवघ्राणेन्द्रियस्य तस्मिन् सूक्ष्मः गन्धः। सः सूक्ष्मोऽपि गन्धः अनुद्भूतः अनुद्भूतेऽपि विषयदेशं प्राप्य उद्भूतस्य कारणं भवति इति। अतः एतन्मते ध्वनिस्फोटयोर्मध्ये भेदः वर्तते इति द्वितीयं मतम्। वैयाकरणानां किं मतं विद्यते भर्तृहरिः किं वाञ्छति एतद् विषये इदानीं समाधानं न भवति। मात्र अस्मिन् पद्ये मतद्वयम् उपस्थापितवान्। तत्र अग्रिमा या कारिका विद्यते, अग्रिमं यत् पद्यं विद्यते तस्मिन् पद्ये स्वकीयं सिद्धान्तं वदति। यद् भवद्भिः यः प्रतिपादितः, भवद्भिः येन मतम् उपस्थापितवान् येन मतम् उपस्थापितं यद् इन्द्रियाणि अज्ञातानि सन्ति, अज्ञातान्यपि इन्द्रियाणि विषयस्य प्रकाशकानि भवन्ति। स्वस्वविषयस्य निर्धारितस्य स्वस्वविषयस्य प्रकाशकानि भवन्ति। अतः विषय इन्द्रिययोर्मध्ये यथा भेदः अस्ति अभेदः नास्ति, तद्वदेव ध्वनिस्फोटयोर्मध्ये भेदः वर्तते। येन मतं भवद्भिर्प्रतिपादितं तन्न समीचीनं प्रतिभाति। कारणं ध्वनिस्फोटयोः मध्ये विभिन्न प्रयत्न साध्यानां क्रमेण उत्पन्नमानानां नानावर्णध्वनीनां यदि
प्रत्येकं स्फोटस्य व्यञ्जकत्वे द्वितीयादि उच्चारण वैयर्थ प्रसंगः भविष्यति। अथ च एकं पदम् एकं वाक्यम् इति व्यवहारानुपपत्तिश्च भविष्यति। समुदितानां व्यञ्जकत्वं समुदितानां ध्वनीनां व्यञ्जकत्वमपि वक्तुम् अशक्यम्, यतो हि उच्चरित प्रध्वंसिनां तेषां समुदायः संभवात्। एवं रीत्या कंठादि स्थानेषु वायुना अभिघातेन यह वर्णः अभिव्यक्तः वर्णः व्यक्तो जातः एवं भूतः ध्वनिः अत्र विवक्षितः। कंठादि स्थानेषु यस्य वायोः अभिघातः यस्य वायोः संयोगः तेन वायुसंयोगजन्याभिघातेन वर्णस्य अभिव्यक्तिः। तत्र इंद्रियवत् अत्र ध्वनिः न विद्यते, यतो हि तत्तदस्थानेषु वायोः संयोगः भवति। तेन संयोगेनैव वायु संयोग विभागाभ्यामेव तत्तद वर्णस्य अभिव्यक्तिः। वायु संयोग विभागाभ्याम यतः वर्णस्य अभिव्यक्तिः, अतः अत्र ध्वनिः अज्ञातः सन् इंद्रियवत् वर्णस्य प्रकाशकः स्फोटस्य प्रकाशकः न भवितुमर्हति। अतः ध्वनिस्फोटयोर्मध्ये भेदः न वक्तुं शक्नुमः, किन्तु ध्वनिस्फोटयोर्मध्ये अभेदः। इदमेव मतं वैयाकरणानां। तदेव इदानीं प्रतिपादयति यत् यथा अनुवाकः श्लोकः वा षोढत्वम् उपगच्छति, तथा सः ग्रन्थः आवृत्त्या प्रत्यावृत्त्या वा न तु निरूप्यते इति अस्य पद्यस्य अन्वयः। अर्थः अयं विद्यते, तात्पर्यम् इदं विद्यते यद् यथा येन प्रकारेण अनुवाकत्वं वेदे मंत्राणाम् अध्याय विशेषः एव अनुवाकः। अध्याय विशेषत्वमेव अनुवाकत्वं। वेदे मंत्राणाम् अध्याय विशेषः यः कश्चन सः एव अनुवाकपदवाच्यः। श्लोकः कः? तो चरण चतुष्टयात्मक छंदोबद्ध पद समुदायः श्लोकः। वस्तुतः श्लोकः किं भवति? श्लोकस्य किं लक्षणं? तो चरण चतुष्टयात्मकः छंदोबद्ध पद समुदायः श्लोकः इति। तत्र नानात्वेपि अर्थात एकस्मिन् अनुवाके नाना मंत्राणां विद्यमानत्वेपि संकलनया समूहालंबनात्मक एक स्मृति बुद्धि विषयत्वेन एकत्वेन व्यपदेशे उपगच्छति व्यवहारः भवति। एवमेव सः ग्रन्थः अनुवाकः पुनराभीक्षणेन पाठेन
तत्र भेदः न भवति आवृत्ति भेदेन न नाना उच्यते प्रत्युत एकः एव व्यवह्रियते। तद्वदेव पूर्व पूर्व ध्वनि संस्कार सहकृत चरमो ध्वनि समुदित एक बुद्धि विषयः सन् पूर्णं रूपं प्रकाशयितुं समर्थो भवति। न तु एकैकः एव इति सर्वेषां ध्वनीनां सार्थक्यम् स्फोट तथा स्फोटे बोध्यमिति। इति तु शब्दार्थः तात्पर्यमस्ति अस्याः कारिकायाः। यद् अनुवाकः अनुवाकः कः वेदे मंत्राणाम अध्याय विशेषः अनुवाकः चरण चतुष्टयात्मकः छंदोबद्ध पद समुदायः श्लोकः। तो अनुवाकः स्यात् श्लोको वा स्यात् तद एक देश पद श्लोके पदस्य श्रवणे अनुवाके मंत्रस्य श्रवणे स्फुटम् अप्रकाशमानोपि चरम पद श्रवणे पूर्व पूर्व पद पदाहितः यः संस्कारः तत्संस्कार बलात् संबलित एक बुद्धि विषयतया समबलित एक बुद्धि विषयः स्फुटतरः प्रकाशमानः एकत्व व्यपदेश व्यवहार कारणं भवति। इदमपि वक्तुं शक्नुमः यद् वेदस्य अनुवाक नामकः यः मंत्रभागः तस्मिन् अनुवाके अनेके मंत्राः सन्ति। समेषां मंत्राणां कृते अनुवाक समेषां मंत्राणां व्यवहारः अनुवाक पदेन भवति। एवमेव चरण चतुष्टयात्मकः यः पद समुदायः समेषां कृते एव अनेक पदानां कृते एव समुदित रूपस्य कृते एव श्लोकः व्यवहारः इति। यदा अनुवाकस्य श्लोकस्य वा कश्चन जनः यः अध्यापयिता भवति सः मंत्रं पाठयति। एकदा मात्र उच्चारणेन मंत्रस्य अभ्यासः न भवति चेत् पुनः पुनः तस्य मंत्रस्य उच्चारणं करोति। तो पुनः पुनः तस्य मंत्रस्य उच्चारणे किं तस्मिन् मंत्रे भेदः भवति। पुनः श्लोकस्य अभ्यासाय पुनः पुनः यदि पदस्य आवृत्तिं करोति किं तत्र श्लोके भेदः भवति न भवति। एवमेव ध्वनीनां भेदेपि स्फोटे भेदः न भवति। स्फोटाभिव्यक्ति हेतवः पूर्व पूर्व ध्वनयः स्फुटं स्फोटं पूर्व पूर्व ध्वनय स्फुटं अप्रकाशयन्तोपि क्रमेण उत्पद्यमानाः स्वस्वसंस्कारात् स्वस्वसंस्कारम् आदधानः चरम ध्वनि आविर्भावे पूर्वाहित संस्कार बलात् संकलित एक स्मृति बुद्धि विषयतां प्राप्ताः स्फुटतया स्फोटतत्वं प्रकाशयन्ति। इदमेव ध्वनीनां व्यंजकत्वम्। एवं सति ध्वनीनां स्फोट व्यंजकत्वे सिद्धे ध्वनीनां स्फोट व्यंजकत्वं सिद्ध्यत्येव।
स्फोटस्य एकत्वात् पद वाक्यैकत्व व्यपदेशोपि व्यवहारः भवति। व्यंजकानां ध्वनीनां नानात्वम् उपादाय अपि पदवाक्य नानात्व व्यपदेशो भवति, परं तैः स्फोट स्वरूपतः न भिद्यते, यथा मंत्रे भेदः न भवति, श्लोके भेदः न भवति। समूहालंबनात्मिकया उपस्थित्या एकत्व व्यवहारः एव तत्र भवति। किंतु अन्येषां मते वर्णानाम् उच्चारित प्रध्वंसित्वेन स्थिरस्य कस्यचन वस्तुनः अभावे पूर्व वर्णानाम् उत्तर संस्काराधाना संभवेन चरम वर्णे पूर्व वर्ण संस्कार सहकारस्य न वक्तुम अशक्यतया तेषाम् एक स्मृति बुद्धि विषयत्वेन समुदायो न संभवति। एवं सति तदैक्यमादाय पदवाक्यैक्य व्यपदेशोपि असंभवः दुर्वचः। एवं सति ध्वनिस्फोटयोः मध्ये तन्मते भेदः भवति। ध्वनि व्यतिरिक्त स्फोट स्वीकारे तु ध्वनिः भिन्नः स्फोटः भिन्नः उभयोर्मध्ये भेदः यदि एवं स्वीक्रियते तदा निश्चप्रचमेव शब्दस्वरूपम् आद्यन्तं यावत् आदितः आरभ्य अन्तं यावत् स्वाभिव्यंजक यावत् ध्वनिरूपरूषितः एव स्फोटः बुद्धौ सन्निविष्टः श्रावण प्रत्यक्ष विषयः पौर्वापर व्यवहार विषयश्च भवति। अतः यन्मते ध्वनिस्फोटयोः मध्ये भेदः तन्मतम् अस्माभिर्मते तन्मतम् अस्मन्मतेन समीचीनं प्रतिभाति। परः सन्निकर्षः संहिता इत्यस्मिन् सूत्रेऽपि भगवता भाष्यकारेण उक्तं यद् बुद्धौ कृत्वा सर्वाश्चेष्टाः करताः धीरस्तन्वनीतिः शब्देनर्थान् वाच्यान् दृष्ट्या बुद्धौ कुर्यात् पौर्वापर्यमिति। अनेन पद्येन धीरः तात्पर्यम् इदमस्ति। अस्य पद्यस्य भाष्योक्त पद्यस्य यदि धीरः ध्यानशीलः सर्वान् शब्दान् बुद्धौ प्रतिबिंबितान् कृत्वा शब्देन वाच्यानर्थान् बुद्धिदेशे दृष्ट्वा तत्रैव पौर्वापर्य व्यवहारं कुर्यात्। बुद्धिदेशे एव पौर्वापर्य व्यवहारम्, अन्यत्र पौर्वापर्य व्यवहारः न भवति। एवं सति प्रयत्न विशेष साध्या ध्वनयः तावान् सखंड वर्ण पदवाक्य स्फोटान् उपाय भूतान् प्रकाशयन्तः अपि अन्ते साकल्येन एकमेव अखंड स्फोटं वास्तवं प्रकाशयन्ति। इदमेव तात्पर्यं भगवता भाष्यकारस्य। अतः ध्वनि भेदेपि स्फोट भेदः कदापि न भवितुमर्हति।
अथ च ध्वनिस्फोटयोर्मध्ये भेदः नास्ति अयमेव सिद्धान्तः वैयाकरणानाम् अद्य अत्रैव पाठं समापयामि कारिकाद्वयस्य यद् रहस्यमस् आसीत् तद् रहस्यमस्माभिः उद्घाटितं पुनः स्वः क्रम प्राप्ता या कारिका या कारिका भविष्यति तद् विषय व्याख्यानं यथामति करिष्यामि। अद्य गुरुपूर्णिमा वर्तते इति भवन्तः सर्वे संस्कृतज्ञाः जानन्ति एव। मध्ये मध्ये दूरभाषाङ्कः आगच्छति। जनाः मां गुरुं मत्वा सम्पर्कं कुर्वन्ति। भवतु सः सम्पर्कः व्यावहारिकः एव, किन्तु बहवः जनाः दूरभाषमाध्यमेन सम्पर्कं कृतवन्तः सन्ति। अतः व्यवधानं भवति। एतावता निर्धारितः यः कालः, निर्धारितश्च यः विषयः, सः विषयोऽपि समाप्तः। कारिकाद्वयस्य व्याख्यानम् अनुदिनं करोमि। कारिकाद्वयस्य व्याख्यानं जातम्। अतः अद्यैव पाठं समापयामि। भवतां समेषां गुरुपूर्णिमायाः शुभाशयाः। भवतां समेषाम् अनुजानां जीवने विद्यायाः संवर्धनं भवेत् इति भगवन्तं विश्वनाथं महाकालं च प्रार्थये। भवतां जीवने उत्तरोत्तरवृद्धिः स्यात् इति कामये। इति उक्त्वैव अहं विरमामि।